ಹಾಯ್ ಎವ್ರಿ ಒನ್ ಎಲ್ಲರಿಗೂ ವರಮಹಾಲಕ್ಷ್ಮಿ ಹಬ್ಬದ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು ಈ ಲಾಗು ಒಂದು ಹಬ್ಬದ ಲಾಗ್ ಆಗಿರುತ್ತೆ ಇವತ್ತು ಏನೇನು ಅಡುಗೆ ಮಾಡಿದ್ದೀವಿ ಏನೇನು ಮಾಡ್ತೀವಿ ಅಂತ ಈ ವಿಡಿಯೋನಲ್ಲಿ ನಾನು ತೋರಿಸಿರ್ತೀನಿ ಸೊ ನೋಡ್ಕೊಂಡು ಬನ್ನಿ मनस वन्दित सुन्दरी माधवी चन्द्रसहोदरी हे मम ये वन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित शातियुते जय जय हे कामिनी आदिलक्ष्मी सदा पालयमा कल मा नाशरिकामिनी नाशरिकामिनि वैदिकरूपिणि वेदमये क्षीरसमु वासिनि पादयुते जय जय कामिनी धान्यलक्ष्मी सदा पालय मा जय वरवर्षिणि वैष्णविभार्गवी मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्र नूते भवभयहारिणि पापविमोचनि साधु जनाश्रित पादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदा पालय मा जय जय दुर्गति नाशनिकामिनि सर्वफलप्रद शास्त्रमये

ऐख गवाहनि मोहिनी रागविवर्धिनी रागविवर्धिनि ज्ञानमये गुणगणवारिधलोकहितैषिणी सर्वसप्तभूषित